अर्जुन उवाच, अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः, अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। अर्जुन उवाच। अर्जुन उवाच। अथ केन प्रयुक्तोऽयम्। अथ केन प्रयुक्तोऽयम्। पापं चरति पुरुषः। पापं चरति पुरुषः। अनिच्छन्नपि वार्ष्णेय। अनिच्छन्नपि वार्ष्णेय। बलादिव नियोजितः। बलादिव नियोजितः। अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः। अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः। अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः। अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। ಶ್ಲೋಕಾರ್ಥ. ಎಲೈ ಕೃಷ್ಣ, ಹಾಗಾದರೆ ಈ ಪುರುಷನು ತಾನು ಇಚ್ಛಿಸದೇ ಇದ್ದರೂ ಸಹ ಯಾವುದರಿಂದ ಪ್ರೇರಿತನಾಗಿ ಬಲಾತ್ಕಾರಕ್ಕೆ ಒಳಪಟ್ಟಂತೆ ಪಾಪವನ್ನು ಮಾಡುತ್ತಾನೆ?